गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनुशृण्वन्नोतिभिः सीदसाधनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाचनीवती धीनामवित्र्यवतु श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ नमो भगवते रुद्राय। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैयदायुः। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। अथात पञ्चाङ्गरुद्राणां न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं या आख्यास्यामः। हरिः ॐ। ओङ्कारमन्त्रसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ नमस्ते रुद्रवन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात इषः शिवतमा शिवं बभूवते धनुः शिवा शरव्याया तव तया नो रुद्रमृडया। ॐ नमो भगवते रुद्राय। ॐ पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ निधनपतये नमः। निधनपतान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत्सोमस्य सूर्यस्य सर्वलिङ्गगस्तापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय। ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ शिं अपैतु मृत्युरमृतन्न आगन् वैवस्वतो नो अभयं कृणोतु। परणं वनस्पतेरिवाभिनश्यतागुं रजस्सशतान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय। शिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ वां प्राणानां ग्रन्थिरसिरुद्रो मा विशान्तकः तेनान्नेना आप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय। वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्रस्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ यं यो रुद्रो अग्नौ यो अप्सुय ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय। यं ॐ ऊर्ध्वाङ्गरुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ
तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। संवर्ताग्नितडिप्रदीप्तकनकप्रस्पद्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अद्देन्दुद्धितिलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः। ॐ नमो भगवते रुद्राय। नमो पूर्वमुखाय नमः। ॐ भूर्भुवस्सुवः। ॐ हं अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। कालाभ्रभ्रवराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्गीर्णदंशाङ्कुरं सर्पप्रोतकपालसुक्तिसकलौ याकीर्णसच्चेखरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम्। ॐ नमो भगवते रुद्राय। मम ॐ दक्षिणमुखाय नमः। ॐ भूर्भुवस्सुवः। ॐ सिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः। प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुद्गणैस्तुतिपदैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम्। ॐ नमो भगवते रुद्राय। सिं ॐ पश्चिममुखाय नमः। ॐ भूर्भुवस्सुवः। ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणलसः संसक्तकरुणोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम्। ॐ नमो भगवते रुद्राय। वाम ॐ उत्तरमुखाय नमः। ॐ भूर्भुवस्सुवः। ॐ यं ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। व्यक्ताव्यक्तगुणेतरं परतरं षट्त्रिंशतत्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः। ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं कव्यापि तेजोमयं शान्तं पञ्चममीश्वरस्य वदनं कव्यापि तेजोमयम्। ॐ नमो भगवते रुद्राय। यं ॐ ऊर्ध्वमुखाय नमः। पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां शर्वो ह्याग्नेय्यां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायव्यान् नीललोहितः ऊर्ध्वे त्रिलोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्रमर्चयेतु न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः। या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिशाकसीः शिखायै नमः। अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि तेषाघुं सहस्रयोजने वधन्वानि तन्मसि शिरसे नमः। सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषाघुं सहस्रयोजने वधन्वानि तन्मसि ललाटाय नमः। अगुंसस्सुषिषद्वसुरन्तरिक्षसद्दोता वेदिशदतिधिर्दुरो नसतु नृसद्वरसदृतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतु
भ्रुवोर्मध्याय नमः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् नेत्राभ्यां नमः नमस्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वै सन्ताय च कर्णाभ्यां नमः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते नासिकाभ्यां नमः अवतत्यदनुस्त्वगुं सहस्राक्षशिते शुधे निशीर्यशिल्याणां मुखा शिवो नः सुमना भव मुखाय नमः नीलग्रीवासितिकण्ठाः सर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवासितिकण्ठादिवगुं रुद्रा उपसृताः तेषागुं सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्त्वायुधाय नातताय दृष्णवे उवाभ्यामुतते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः याते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य धुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकाय तनयाय मणिबन्धाभ्यां नमः ये तीर्थानि प्रसरन्तु सुकावन्तो निषङ्गिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि हस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तज्जनेभ्यां नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्धरूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यां नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतय उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्यां नमः नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो रदघारेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्यां नमः विद्युं धनुक्कवर्धिनो विशल्यो बाणवागुम् उत अनेसन्नस्येषव आभुरस्य निसङ्गतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमां नाभ्यै नमः मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निदाय कृत्तिं वसान आचरपिनाकं बिभ्रदागहि कट्यै नमः ये भूतानामधिपतयो विशिकाशक्कपद्धिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनानो तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्यां नमः सचिराजातवेदा अक्षरं परमं पदं वेदानागुं शिरवुत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सुवरो अपानाय नमः मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधेप्यतरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः ऊर्भ्यां नमः एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो तेह्यवतधन्वा पिनाकहस्तकृत्तिवासाः
जानुभ्यां नमः सगुं सृष्टस्य सोमपा बाहुषद्यूर्ध्वधन्वा प्रतिहिता विरस्तां बृहस्पते परिदीया रदेन रक्षोहामित्रागुम् अपबाधमानः जङ्गाभ्यां नमः विश्वम्भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतो सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु गुल्पाभ्यां नमः ये पदां पतिरक्षय ऐलवृदा युव्युतः तेषागुं सहस्रयोजने वदन्वानि तन्मसि पादाभ्यां नमः अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहीगुश्च सर्वाञ्जम्बयन् सर्वाश्च यातु धान्यः कवचाय नमः नमो बिल्मिने च कवचिने च नमस्रुताय सुश्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अतो ये अससत्त्वानो हन्तेभ्यो करन्नमः नेत्रत्रयाय वौषटो प्रमुञ्च धन्वनस्त्वमुभयोरात्रियोज्यां याश्च ते हस्तैषवपराता भगवो वपाम् अस्त्राय पटो य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि इति दिग्बन्धः ओ नमो भगवते रुद्रायेति नमस्कारान्यसेतु ॐ मूर्ध्यै नमः नं नासिकायै नमः मों ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः द्रां नाभ्यै नमः यं पादाभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊरुभ्यां नमः अघोरेभ्योदघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्धरूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् मुखाय नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो मूर्ध्न्यै नमः अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्रीश्छन्दः हंसगायत्री प्रसादसिद्ध्यद्दे हंसगायत्री जपे विनियोगः हंसाम् अंगुष्ठाभ्य नमः हंसीं तज्जनेभ्य नमः हंसों मध्यमाभ्य नमः हंसैं अनामिकाभ्य नमः हंसौं कनिष्ठिकाभ्य नमः हंसः करतलकरपृष्ठाभ्य नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसों सिकायै वषटो हंसैं कवचाय हुं हंसौं नेत्रत्रयाय वौषटो हंसः अस्त्राय पटो ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः गमागमस्थं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्तन्नमामि हंसं परमात्मरूपं देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् हंस हंस परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसेति यो ब्रूयादहंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा ततः सम्पुटमारभेत् ॐ भूर्भुवस्सुवः ॐ त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सूरमिन्द्रं हुवेनु शुक्रं पुरोहोतमिन्द्रगुस्वस्ति नो मघवादात्विन्द्रः ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः
ॐ भूर्भुवस्सुवः ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाजसेष्ठाः यजिष्ठो वह्नितमस्सोऽसु शानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मत् ॐ नमो भगवते रुद्राय नम ॐ आग्नेयदिग्भागे अग्नये नमः ॐ भूर्भुवस्सुवः ॐ सुगन्नः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामाम् ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सातयित्या नमो देवि निरृते तुभ्यमस्तु ॐ नमो भगवते रुद्राय भं ॐ निरृतदिग्भागे निरृतये नमः ॐ भूर्भुवस्सुवः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोधुर्सगुं समान आयुप्रमोषीः ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं आनो नियुद्भिस्यतिनिभिरद्धरं सहस्रणीभिरुपयाहि यज्ञं वायो अस्मिनि हविषि मादयस्व यूयं पात स्वस्तिभिः सदा नः ॐ नमो भगवते रुद्राय वं ॐ वायवदिग्भागे वायवे नमः ॐ भूर्भुवस्सुवः ॐ तें वयगुं सोमौ व्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो असीमहीम् इन्द्राणी देवी सुभगा सुपत्नीं ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ रुं तमीशा आनञ्जगतस्तस्तु षष्पतिं धियं जन्ममवसे होमये वयं पूषाणो यदा वेदसामसद्धृधे रक्षिता पायुरदब्धस्वस्तये ॐ नमो भगवते रुद्राय रुं ॐ ईशान्यदिग्भागे ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ ध्राम् अस्मे रुद्रामेहना पर्वतासो उत्रहत्ये बरहूतौ शजोषाः यः शंसते सुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः ॐ नमो भगवते रुद्राय द्राम् ॐ ऊर्ध्वदिग्भागे आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं स्योना पृथिवी भवान् रुक्षरा निवेशनीं यच्चानः शर्मसप्रदाः ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सोरमिन्द्रं उवेणुशक्रं पुरोहूतमिन्द्रग्स्वस्ति नो मघवादात्विन्द्रः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे ललाटस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाजसेष्ठाः यजिष्ठो वह्नितमस्सोऽसु शानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मत् ॐ नमो भगवते रुद्राय ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सुगन्नः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः
ॐ भूर्भुवस्सुवः ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सातयित्या नमो देवि निरुते तुभ्यमस्तु नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय भं ॐ निरुतदिग्भागे मुखस्थाने निरुतये नमः ॐ भूर्भुवस्सुवः ॐ गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणा बन्धमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोद्धुरुसगुं समान आयुप्रमोषीः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियुद्भ्यस्यते नेभिरध्वरं सहस्रनेभिरुपयाहि यज्ञं वायो अस्मिन् हविषिमादयस्व योऽयं पात स्वस्तिभिः सदा नः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय वं ॐ वायवदिग्भागे नासिकास्थाने वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वयगुं सोमव्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो असीमहि इन्द्राणी देवी सुभगा सुपत्नीं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे जठरस्थाने कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ रुं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तमीश आनञ्जगतस्तस्तु षष्पतिं धियं जन्ममवसे होमये वयं पूषाणो यदा वेदसामसद्भृदे रक्षिता पायुरदब्धस्वस्तये नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय रुं ॐ ईशानदिग्भागे नाभिस्थाने ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रा मेहना पर्वतासो उत्तहत्ये बरहूतौ शजोषाः यस्यंसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माभवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्योना पृथ्वीभवारुक्षरा निवेशनीं यच्चानः शर्मसप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पादस्थाने पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ अं विभूरसि प्रवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ शिखास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ आं वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ शिरसि स्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ यं स्वात्रोषि प्रसेता रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय इं ॐ मूर्ध्यस्थाने रुद्राय
रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ ईं तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ईं ॐ ललाटस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ उसिकसि कवि रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ नेत्रस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ अङ्गारिरसि बम्बारि रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ कर्णस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ अवस्युरसितुवस्वा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ मुखस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ स्यन्द्यूरसि मार्जालीयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ कण्ठस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ सम्राडसि कृशाणु रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ बाहुस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ परिसध्योऽसि पवमानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ हृदयस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ ये प्रतक्वासि नमस्वा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ नाभिस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ ऐं असमृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ऐं ॐ कटिस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ ऋतधामासि सुवर्ज्योति रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ ऊरुस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ ब्रह्मज्योतिरसि सुवद्धामा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ जानुस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ अजो ओस्येकपात् रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ जङ्गास्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ अहिरसि बुध्नयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ भूर्भुवस्सुवरों पादयोस्थाने रुद्राय नमः। त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति। ततो भूतप्रेतपिशाचबद्धब्रह्मराक्षसयक्षयमदूतशाकिनी डाकिनी अग्निसर्पस्वापदं शत्रुतस्करज्वराद्युपद्रवजोपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमानं रक्षन्तु सकुटुम्बानां रक्षन्तु सर्वान् महाजनान् रक्षन्तु। मनोज्योतिर्जुषदामाज्यं विच्छिन्नै यज्ञगुं समिमं ददातु। या यष्टावुषसो निमुचश्चताः सन्दधामि हविषा घृतेन गुह्याय नमः। अवो ओदग्निः समिदा जनानां प्रतिदेनुमिवायतीमुषासं यः वा इव प्रवयामुज्जिहाना प्रबाणवस्य स्रतेनाकमच्चां नाभ्यै नमः। अग्निर्मूर्धा दिवः ककुत्पतिपृथिव्या अयम् अपागुं रेतागुं च जिन्वती हृदयाय नमः। मूर्धानं दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं कविगुं सम्राजमदितिं जनानामासन्नापात्रं जनयन्त देवाः।
कण्ठाय नमः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजावृतेनाभिवस्तां पुरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः मुखाय नमः जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैद्युतोऽसि सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्ट्यं दददव्याववृस्वां शिरसे नमः ब्रह्मा आत्मन् वदसृजतां तदकामयतां समात्मना पद्येति आत्मन्नात्मन् इत्यामन्त्रयतां तस्मै दशमगुंहूतप्रत्यशृणोतु सदशहूतो भवतु दशहूतो ह वै नामैषः तं वा एतं दशहूतगुं सन्तं दशहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन् इत्यामन्त्रयतां तस्मै सप्तमगुंहूतप्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो ह वै नामैषः तं वा एतं सप्तहूतगुं सन्तं सप्तहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन् इत्यामन्त्रयतां तस्मै षष्ठगुंहूतप्रत्यशृणोतु स षड्ढूतो भवतु षड्ढूतो ह वै नामैषः तं वा एतगुं षड्ढूतगुं सन्तं षड्ढूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन् इत्यामन्त्रयतां तस्मै पञ्चमगुंहूतप्रत्यशृणोतु स पञ्चहूतो भवतु पञ्चहूतो ह वै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन् इत्यामन्त्रयतां तस्मै चतुर्दगुंहूतप्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो ह वै नामैषः तं वा एतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीतु त्वं वै मे नेदिष्टुगुंहूतप्रत्यस्रौषीः त्वयैनानाख्यातार इति तस्मानुहैनागुश्चतुर्हूतार इत्याशिक्षते तस्मा आशुश्रूषपुत्रा नागुंहृदतमः नेदिष्टो हृद्यतमः नेदिष्टो ब्रह्मणो भवति य एवं वेद आत्मने नमः येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तहोता तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यः संयतमनुसयन्ति प्रायणस्तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो यज्ञे कृण्वन्ति विदधेषु धीराः यदपूर्वै यक्षमन्तः प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो दधश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरुते किञ्चन कर्म क्रियते तन्मे मनस्सिव सङ्कल्पमस्तु सुषारदिरस्वानि वयन्मनुष्यान्ने नीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरञ्जिविष्ठं तन्मे मनस्सिव सङ्कल्पमस्तु यस्मिन् रुचः सामयजोगुंसि यस्मिन् प्रतिष्ठारदनाभाविवाराः यस्मिग्गश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यदत्र षष्ठं त्रिशतगुं सुवीरै यज्ञस्य गुह्यन्नवनाभमाय्यं दश पञ्चत्रिगुंशतै यत्परञ्च तन्मे मनस्सिव सङ्कल्पमस्तु यज्जाग्रतो धूर्रमुदैति दैवं तदु सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येन द्यौ पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषि सञ्चरन्तं तन्मे मनस्सिव सङ्कल्पमस्तु
अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मतरं ज्ञेयं तन्मे मनस्सिव सङ्कल्पमस्तु एका च दशशतं च सहस्रं चायुतं च नुयुतं च प्रयुतं चाद्भुतं च यद्भुतं च तन्मे मनस्सिव सङ्कल्पमस्तु ये पञ्चदशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निशिस्तेष्टकास्तगुं शरीरं तन्मे मनस्सिव सङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनस्सिव सङ्कल्पमस्तु यस्त्यैतं धीरा आपुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतुमिन्दुं स्थावरं जङ्गमं द्यौराकाशं तन्मे मनस्सिव सङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परं यत्परात् परतो ज्ञेयं तन्मे मनस्सिव सङ्कल्पमस्तु परात् परतरो ब्रह्म तत्परात् परतो हरिः तत्परात् परतो दीचस्तन्मे मनस्सिव सङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यः सामादर्वैश्च तन्मे मनस्सिव सङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनस्सिव सङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनस्सिव सङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते एह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनस्सिव सङ्कल्पमस्तु गोभिर्जुष्टन्दनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनस्सिव सङ्कल्पमस्तु त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् तन्मे मनस्सिव सङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनस्सिव सङ्कल्पमस्तु कैलासशिखरावासं हिमवद्भ्यरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनस्सिव सङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवत विश्वतस्पातु सम्बाहुभ्यान्नमतिसम्पतत्रैर्द्या वा पृथिवी जनयन् देव एकस्तन्मे मनस्सिव सङ्कल्पमस्तु चतुरो वेदानधीत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनस्सिव सङ्कल्पमस्तु मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते तन्मे मनस्सिव सङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितम् मानो वधेप्यतरं मोतमातरं प्रिया मानस्तनुवो रुद्रेशस्तन्मे मनस्सिव सङ्कल्पमस्तु ऋतकुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनस्सिव सङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मूढुष्टमाय तव्यसे ओचेमचन्तमगुं हृदे सर्वो ह्येषरुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनस्सिव सङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह सबुद्धिया उपमा अस्य विष्टा सतश्च योनिमशतश्च विवस्तन्मे मनस्सिव सङ्कल्पमस्तु यप्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनस्सिव सङ्कल्पमस्तु या आत्मदा बलदा यस्य विश्व उपासते प्रशिषै यस्य देवाः यस्य छायामृतै यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनस्सिव सङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनस्मृतो तन्मे मनस्सिव सङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनस्सिव सङ्कल्पमस्तु गन्धद्वारान्तरादर्शा नित्यपुष्टाङ्करीषिणीं ईश्वर्युगुं सर्वभूतानां तामिवोपह्वये श्रियं तन्मे मनस्सिव सङ्कल्पमस्तु नमकञ्चमकञ्चैव पुरुषोक्तञ्च यद्विदुः महादेवं च तत्तुल्यं तन्मे मनस्सिव सङ्कल्पमस्तु य इदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः
ते परं मोक्षं गमिष्यन्ति तन्मे मनः शिवसङ्कल्पमस्तु। ॐ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः। सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष ये वेदगुं सर्वं यद्भूतै यच्च भव्यम् उतामृतत्तस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽध्वपदयत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वङ्घ्यक्रामतो शासनानसने अभि तस्माद्विराडजायतां विराजो अधिपूरुषः स जातो अत्यरिच्यतां पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वतां वसन्तो अस्यासीदाज्यं ग्रीष्मयद्मस्य रद्धभिः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवायज्ञं तन्वाणाः अबध्नन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः वृषः सामानि जज्ञिरे छन्दाहुं च जज्ञिरे तस्मात् यजुस्तस्मादजायताम् तस्मादस्वा अजायन्ताम् एके चोभयाततः गावो हजज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य द्वैस्यः पद्भ्यागुं शूद्रो अजायताम् चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायतां मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायतां नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्ततां पद्भ्यां भूमिर्दिशस्त्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहारां चक्रप्रविद्वान् प्रदिशस्ततस्रः तमेवं विद्वानमृतः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः। ॐ नमो भगवते रुद्राय पुरुषोक्तगुं शिरसे स्वाहा। अद्भ्यः सम्भूतपृथिव्ययसाच्च विश्वकर्मणः संवर्तताधिं तस्य त्वस्था विददद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं यद्वा नमृत इह भवति नान्यः पन्था विद्यते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिनव्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणाम्। ॐ नमो भगवते रुद्राय उत्तरनारायणगुं शिखायै वषटो आशुस्सिसानो वृषभो न युग्मो घना घनः क्षोभनसरसनीनां संक्रन्दनो निमिष एकवीरस्य तगुं सेना अजयः साकमिन्द्रः संक्रन्दनेन निमिषेण दृष्णुना युत्कारेण दुश्चवनेन दृष्णुना
तदिन्द्रेण जयतसः सहद्वै युधो नरहिषु हस्तेन वृष्णाम् सैषु हस्तैः सनिसङ्गिभिर्वसे सग्स्रष्टा सयुत इन्द्रो गणेन सगुं सृष्टसि सोपा बाहुषद्यूर्ध्वधन्वा प्रतिहिता विरस्ताम् बृहस्पते परिदीया रदेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेना प्रवृणो युधाजयन्नस्माकमेध्यभितारधानाम् गोत्रभिदं गोविदं वज्रबाहुं जयन्तवज्नप्रमुणन्तमोजसाम् इमगुं स जाता अनुवीर्ययन्द्रं यद् विमगुं स जाता अनुवीरयद्वमिन्द्रगुं सकायोऽनुसगुं रबद्धं बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सह मानवग्रहाम् अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररदमातिष्ठ गोवितोम् अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुश्चवनपृतनाषाढयुध्योऽस्माकगुं सेना अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञादित्यानां मरुतागुं सद्दवग्रम् महामनसा भुवनच्चवानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्द्रः समृतेषु द्वसे स्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरावुत्तरे भवन्त्वस्मानुदेवा अवताहवेषु उद्दर्शयमगवन्नायुधान्युः सत्त्वनामामकाणां महागुंसीम् उद्वृत्रहन् वाजिनान् जयतामेतु घोषः उपप्रेतजयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वश्शर्म यच्चत्वना दृश्या यदा सदा अवसृष्टा परापतशरव्ये ब्रह्मसगुंसिता गच्छामित्रान् प्रविश महिषान् कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणा सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वः शर्म यच्छतु असुरा न जयन्तदप्रतिरदस्या प्रतिरदत्वं यदप्रतिरदं द्वितीयो होतान् वाह प्रत्येव तेन यजमानो भ्रातृव्यां जयत्यदो अनभिजितमेवाभिजयति दशच्चं भवति दशा अक्षरा विराड् विराजेमौ लोको विधृता वनयोर्लोकयोर्विधृत्याम् अधो दशा अक्षरा विराडन्नं विराज्येवान्नाध्ये प्रतितिष्ठत्यस दिवव अन्तरिक्षमन्तरिक्षमिवाग्निद्रमाग्निद्रे ॐ नमो भगवते रुद्राय आशुशुषाणो अप्रधिरधं कवचायहुम् प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तै यावन्तो गृह्य आस्मस्तेभ्यः कमकरं पशूनागुं शर्माचि शर्म यजमानस्य शर्म मे यच्चैक एव रुद्रो न द्वितीयाय तस्थ आकुस्ते रुद्रपशुस्तञ्जुषस्त्वेषसे रुद्रभागः सहस्वस्राम्बिकया तञ्जुजस्व भेषजङ्गवेश्वाय पुरुषाय भेषजमधो अस्मभ्यं भेषजगुं सुभेषजै यदा सती सुगं मेषाय मेष्या अवा आम्बरुद्रमदिमह्यवदेवं त्रयम्बकं यदा न श्रेयसक्करद्यदानो वश्यसक्करद्यदानः पशुमतक्करद्यदानो व्यवसाय यातु त्रयम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयवामृतातु एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवतत धन्वा पिनाकहस्तकृत्तिवासाः प्रतिपूरुषमेककपाला निर्वपतिं जाता एव प्रजा रुद्रान्निर्वदयते एकमतिरिक्तं जनिष्यमाना एव प्रजा रुद्रान्निर्वदयते एककपाला भवन्ति एकधैव रुद्रन्निर्वदयते नाभिघारयति यदभिघारयेतु अन्तरवचारिणगुं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्धि रुद्रस्य बाघधेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिको स्वायामेव दिशि रुद्रं निर्वदयते रुद्रो वा अपसुकाया आहुत्यै नातिष्ठताम् असौ ते पशुरिति निर्दिशेद्व्यन्दिः स्यात् यमेव द्वेष्टिं
तमस्मै पशुन्निर्दिशति यदि न द्विष्यात् आकुस्ते पशुरुतिब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यान् चतुष्पदे जुहोति एष वा अग्नीना षड्भिषो नाम अग्निवत्येव जुहूति मध्यमेन पर्णेन जुहूति सृग्वेषाम् अधो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रन् निर्वधयते एष ते रुद्रभागः सहस्रस्राम्भिकयेत्याह शरद्वा अस्याम्भिका स्वसाम् तया वा एष हिनस्तिं यगुंशिनस्तिं तयैवैनगुं सहसमयते वेहजङ्गव इत्याह यावन्त एव ग्राम्याः पशवः तेभ्यो बेहजं करोति अवाम्बरुद्रमतिमहीत्याः आशिषमेवैतामासास्ते त्रयम्बकयजामह इत्याह मृत्योर्मुक्षेयमामृतादिति वा वै तदाह उत्किरन्ते भगस्य लीप्सन्ते मूते कृत्वा सजन्ते यदा जनय्यते वसङ्करोति तादृगेव ततो एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ते अपः परिषिञ्चते रुद्रस्यान्तरहित्यै प्रवायेते एस्मान् लोकाच्यवन्ते ये त्रयम्बकैश्चरन्ति आदित्यञ्चरुं पुनरेत्य निर्वपति यं वा अदितिः अस्यामेव प्रतितिष्ठन्ति ॐ नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषट् त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं सिद्धो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्गयस्त्वं पूषा विदतः पाशिनुत्मना आवो राजानमध्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयत्नो रचित्ताधिरण्यरूपमवसे गृणुध्वम् अग्निर्होतानि ससादाय जीयानुपस्ते मातुः सुरभावुलोके युवा कविपुरनिष्ठरुता वा दत्ता कृष्णीनामुतमध्ययुद्धः साध्वीमकर्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्यां स आयुराघा सुरभिर्वसानो भद्रामकर्देवहूतिन्नो अध्याम् अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्विरुदः समञ्जन्नं सद्यो जज्ञानो विहीमिद्यो अख्यदा रोदसी भानुना भात्यन्तः त्वे वसूनि पूर्वनेकहोतर्दोषावस्तोरेरिरे यज्ञियासः क्षामे विश्वासौ भगन् यस्मिन् सगं क्षामे विश्वा भुवनानि यस्मिन् सगुं सौभगान् ददिरे पावके तुभ्यन्ता अङ्गिरस्तम विश्वा सुक्षितय पृथको अग्ने कामाय ये मिरे अस्यामतं काममग्ने तवोत्यस्यामरयुगुं रयुवः सुवीरम् अस्याम वाजमविवाजयन्तो स्यामद्युम्नमजराजरन्ते श्रेष्ठय्यविष्टभारताग्ने एद्युमन्तमाभराम् वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्ता अजरेभिर्नानदद्भिर्यविष्टः यः पावकः पुरुतमः पुरूनि यज्ञिरनुयाति वर्वन्नम् आयुष्टे विश्वतो दददयमग्निर्भरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुवामिते आयुर्दा अग्ने हविषोषुषाणो घृतप्रतीको घृतयो निरेधीम् कृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षिताधिमम् तस्मै ते प्रतिहर्यते जातवेदो विशर्षणे अग्ने जनामि सुष्ठितिं देवस्परिप्रथमं यज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सृणर्मणा अजस्रमिन्दान येनञ्जरते स्वाधीः शुचिपावकवन्द्योऽग्ने बृहद्विरोचसे त्वं घृतेभिराहुतः दृशानो रुक्मवर्यावद्यौ दुर्दर्शमायुश्रिये रुचानः अग्निरमृतो अभवद्वयोभिर्यदेनन्द्यौरयनयः सुरेताः आयदिशे नृपतिन्तेज आनुत्सुषुरेतो निशक्त्यन्द्यौरभीके अग्निः सद्दमनवद्यै युवानग्स्वाधियञ्जनयः सोदयच्च स तेजीयसा मनसा त्वोतवुष शिक्षस्वपत्यस्य शिक्षोः अग्ने रायो नृतमस्य प्रभूतौ भूयामते सुष्ठुतयश्च वस्वः अग्ने सहन्तमामरद्युम्नस्य प्रासहारयिं विश्वायच्चर्षणीरभ्यासा वाजेषु सा सहतु
तमग्ने पृतना सहुगुं रयुगुं सहस्व आभराम् त्वगुं हि सत्यो अद्भुतो दाता वाजस्य गोमतः वक्षान्नाय वशान्नाय सोमपृष्ठाय वेधसे सोमैर्विधेयमाग्नये वद्माहि सूनो अस्यद्मसद्वा चक्रे अग्निर्जंसाज्मान्नं सत्वन्नवोर्जसनवोर्जन्धाराजेवजेरवृक्षेक्षे स्यन्तः अग्न आयोगुंसि पवस आशुवोर्जमि सञ्चनः आरे भादस्वदुच्छुनाम् अग्ने पवस्वस्वप अस्मे वच्छस्सु वीर्यं ददत्पोषगुं रयिं मये अग्ने पावकार्यम् अग्ने पावकरोषिषा मन्द्रया देवजिह्वया आदेवान् वक्षियक्षिषां सनपावकदीदिवोऽग्ने देवागुम् इहावहाम् उपयज्ञगुं हविश्चनः अग्निः शुचिव्रततमः शुचिर्विप्रः शुचिः कविः शुचिरोचत आहुतः उदग्ने शुचयस्तव शुक्राभ्राजन्त ईरते तव ज्योतिगुष्यच्छयः त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सद्दो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्घयः त्वं पूषा विदतः पाशिनुत्मनाम् देवा देवेषु श्रेयध्वं प्रथमा द्वितीयेषु श्रेयध्वं द्वितीयास्तृतीयेषु श्रेयध्वं तृतीयाश्चतुर्देषु श्रेयध्वं चतुर्था पञ्चमेषु श्रेयध्वं पञ्चमा षष्ठेषु श्रेयध्वं षष्ठा सप्तमेषु श्रेयध्वं सप्तमा अष्टमेषु श्रेयध्वं अष्टमा नवमेषु श्रेयध्वं नवमा दशमेषु श्रेयध्वं दशमा एकादशेषु श्रेयध्वं एकादशा द्वादशेषु श्रेयध्वं द्वादशा त्रयोदशेषु श्रेयध्वं त्रयोदशाश्चतुर्दशेषु श्रेयध्वं चतुर्दशा पञ्चदशेषु श्रेयध्वं पञ्चदशा षोडशेषु श्रेयध्वं षोडशा सप्तदशेषु श्रेयध्वं सप्तदशा अष्टादशेषु श्रेयध्वं अष्टादशा एकान्नविगुंसेषु श्रेयध्वं एकान्नविगुंसा विगुंसेषु श्रेयध्वं विगुंसा एकविगुंसेषु श्रेयध्वं एकविगुंसा द्वाविगुंसेषु श्रेयध्वं द्वाविगुंसास्त्रयोविगुंसेषु श्रेयध्वं त्रयोविगुंसा चतुर्विगुंसेषु श्रेयध्वं चतुर्विगुंसा पञ्चविगुंसेषु श्रेयध्वं पञ्चविगुंसा षड्विगुंसेषु श्रेयध्वं षड्विगुंसा सप्तविगुंसेषु श्रेयध्वं सप्तविगुंसा अष्टाविगुंसेषु श्रेयध्वं अष्टाविगुंसा एकान्नत्रिगुंसेषु श्रेयध्वं एकान्नत्रिगुंसास्त्रिगुंसेषु त्रिगुंसा एकत्रिगुंसेषु श्रेयध्वं एकत्रिगुंसा द्वात्रिगुंसेषु श्रेयध्वं द्वात्रिगुंसास्त्रयस्त्रिगुंसेषु श्रेयध्वं देवास्त्रिरेकादशास्त्रिस्त्रयस्त्रिगुंसाः उत्तरे भवताम् उत्तरवत्मान उत्तरसत्त्वानः यत्काम इदं जुहूमि तन्मे समृध्यतां वयज्ञस्यामपतयोरयीणाम् ॐ भूर्भुवस्वः स्वाहा ॐ नमो भगवते रुद्राय त्वमग्ने शतरुद्रेयम् इति अस्त्राय पटो ॐ भूर्भुवः सुवरोमिति दिग्बन्धः अगुंसः सुषिषद्वसुरन्तरिक्षसद्धोता वेदिशदतिधुर्धुरो न सतो नृषद्वरसदृतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतो पृथद्विष्णुस्तवते वीर्यायां मृगो न भीमः कुचरो गिरिष्ठाः यस्योरुषस्त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वाम् त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृता आतु तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वदातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टा रूपाणि पिगुंसतु आशिञ्चतु प्रजापतिः धाता गर्भं ददातु ते ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमां वरसा नमः ॐ यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव कयीसे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमां शिरसा नमः
ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरसो वेन आवहां सबुद्ध्या उपमा अस्य विष्टा सतश्च योनिमशतश्च विवहां दृष्ट्या नमः ॐ महिध्यौ पृथिवी च यमै यज्ञं मिमिक्षतां पिपृतान्नो भरीमभिः मनसा नमः ॐ उपस्वासय पृथिवीमुदध्यां पुरुत्रा ते मनुतां विष्टितं जगतो सदुन्दुभे सजूरिन्द्रेण देवैर्दूराद्दवीयो अपसेदशत्रूणुं वचसा नमः ॐ अग्नेनय सुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान् योऽद्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम भुक्तिं विधेमां पद्भ्या नमः ॐ याते अग्ने रुद्रयातनोस्तया नः पाहि तस्या आस्ते स्वाहा याते अग्नेयासया रजासया हरासया तनोर्वर्शिष्टा गह्वरेष्टोऽग्रं वचो अपावधीं त्वेषं वचो अपावधीगुं स्वाहा कराभ्या नमः ॐ इमै यमप्रस्तरमाहि सीधाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा आकविशस्तावहं त्वेनाराजन् हविषा मादयस्वां कर्णाभ्या नमः वरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामोऽष्टाङ्गमुच्यते ॐ शान्तिः शान्तिः शान्तिः।